श्री ऋणमोचन महागणपति स्तोत्रम्। अस्य श्री ऋणमोचन महागणपति स्तोत्रस्य शुक्राचार्य ऋषिः अनुष्टुप् छन्दः। श्री ऋणमोचक महागणपति देवता मम ऋणमोचन महागणपति प्रसाद सिद्ध्यर्थे जपे विनियोगः। रक्तांगम रक्तवस्त्रं सितकुसुमगणः पूजितं रक्तगन्धः चैराब्धो रत्नपीठे सुरतरु विमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टाभयधर्मतुलं चन्द्रमौलिं त्रिनेत्रं ध्याये शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं होकदन्तमेकं ब्रह्मं सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूमाम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणः पूजितं रक्तगन्धः चैराब्धो रत्नपीठे सुरतरु विमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टाभयधर्मतुलं चन्द्रमौलिं त्रिनेत्रं ध्याये शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं होकदन्तमेकं ब्रह्मं सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूमाम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणः पूजितं रक्तगन्धः चैराब्धो रत्नपीठे सुरतरु विमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टाभयधर्मतुलं चन्द्रमौलिं त्रिनेत्रं ध्याये शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं होकदन्तमेकं ब्रह्मं सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महास्तवं महाबलं
महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूमाम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणः पूजितं रक्तगन्धः चैराब्धो रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टाभयधर्मतुलं चन्द्रमौलिं त्रिनेत्रं ध्याये शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं होकदन्तमेकं ब्रह्मं सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूमाम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणः पूजितं रक्तगन्धः चैराब्धो रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टाभयधर्मतुलं चन्द्रमौलिं त्रिनेत्रं ध्याये शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं होकदन्तमेकं ब्रह्मं सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूमाम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणः पूजितं रक्तगन्धः चैराब्धो रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं
दोर्भिः पाशाङ्कुशेष्टाभयधर्मतुलं चन्द्रमौलिं त्रिनेत्रं ध्याये शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तमेकं ब्रह्मं सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूमाम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणः पूजितं रक्तगन्धः चैराब्धो रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टाभयधर्मतुलं चन्द्रमौलिं त्रिनेत्रं ध्याये शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तमेकं ब्रह्मं सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूमाम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणः पूजितं रक्तगन्धः चैराब्धो रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टाभयधर्मतुलं चन्द्रमौलिं त्रिनेत्रं ध्याये शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तमेकं ब्रह्मं सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूमाम्बरं धूम्रवर्णं
धूम्रगन्धानुलेपनं होमधूपप्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणः पूजितं रक्तगन्धः चैराब्धो रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टाभयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्याये शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तमेकं ब्रह्मं सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये ध्रूमाम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणः पूजितं रक्तगन्धः चैराब्धो रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टाभयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्याये शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तमेकं ब्रह्मं सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महास्तवं महाबलं महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये ध्रूमाम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणः पूजितं रक्तगन्धः चैराब्धो रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टाभयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्याये शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं होकदन्तमेकं ब्रह्मं सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं
महास्तवं महाबलं महाविघ्नहरं शम्भुः नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्पोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूमाम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूपप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। इति श्री ब्रह्माण्डपुराणे श्री ऋणमोचन महागणपतिस्तोत्रं सम्पूर्णम्।